चिन्तासन्तानहन्तारो यत्पादाम्बुजरेण वः स्वीयानां तान्निजाचार्यान् प्रणमामि मुहुर्मुहुः। यदनुग्रहतो जन्तुः सर्वदुःखातिगो भवेत् तमहं सर्वदा वन्दे श्रीमद्वल्लभनन्दनम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमामि हृदये शेषे लीलाक्षीराब्धिशायिनम् लक्ष्मीसहस्रलीलाभिः सेव्यमानं कलानिधिम्। चतुर्भिश्च षड्भिर्विराजते योऽसौ पञ्चधा हृदये मम। श्रीगोवर्धननाथपादयुगलम् अय्यङ्गवीनप्रियम् नित्यम् श्रीमसुराधिपम् सुखकरम् श्रीविठ्ठलेशम् मुदा। श्रीमद्वारवतीश गोकुलपति श्रीगोकुलेन्दुम् विभुम् श्रीमन्मन्मथमोहनम् नटवरम् श्रीबालकृष्णम् भजे। श्रीमद्वल्लभविठ्ठलौ गिरिधरम् गोविन्दरायाभिधम् श्रीमद्बालकृष्णगोकुलपतिनाथम् रघूणाम् तथा। एवं श्रीयदुनायकम् किल घनश्यामम् च तद्वंशजान् कालिन्दीम् सगुरुम् गिरिम् गुरुविभुम् स्वीयप्रभुंश्च स्मरेत्। बर्हापीडम् नटवरवपुः कर्णयो कर्णिकारम् बिभ्रद्वासः कनककपिशम् वैजयन्तीम् च मालाम्। रन्ध्रान् वेणोरधरसुधया पूरयन् गोपवृन्दै वृन्दारण्यम् स्वपदरमणम् प्राविशद्गीतकीर्ति। सौन्दर्यम् निजहृद्गतम् प्रकटितम् स्त्रीगूढभावात्मकम् पुंरूपम् च पुनः तदन्तरगतम् प्राविशत्स्वप्रिये। संश्लिष्टावुभयो वभौ रसमयः कृष्णो हि यत्साक्षिकम् रूपम् तत्कृतयात्मकम् परमभिध्येयम् सदा वल्लभम्। श्रीवल्लभप्रतिनिधिम् तेजोराशिम् दयार्णवम् गुणातीतम् गुणनिधिम् श्रीगोपीनाथमाश्रये। सायम् कुञ्जालयस्तातनमुपविलसत् स्वर्णपात्रम् सुधौतम् राजद्यज्ञोपवीतम् परितनुवचनम् गौरमम् भोजवक्त्रम्। प्राणानायम्यनासापुटनिहितकरम् कर्णराजद्विमुक्तम् वन्दे दौन्मीलिताक्षम् मृगमदतिलकम् विठ्ठलेशम् सुकेशम्। इति मङ्गलाचरणम् सम्पूर्णम्। प्राकृतधर्मानाश्रयमप्राकृतनिखिलधर्मरूपमिति निगमप्रतिपाद्यम् यत्तत् शुद्धम् प्राकृतिस्तौमि। कलिकालतमच्छन्नदृष्टित्वाद्विदुषामपि सम्प्रत्यविषयस्तस्य माहात्म्यम् समभूद्भुवि। दया निजमाहात्म्यम् करिष्यन् प्रकटम् हरिः वाण्या यदा तदा स्वास्यम् प्रादुर्भूतम् चकारहि। तदुक्तमपि दुर्बोधम् सुबोधम् स्याद्यथा तथा तन्नामाष्टोत्तरशतम् प्रवक्ष्याम्यखिलागहृत्। ऋषिरग्निकुमारस्तु नाम्नाम् छन्दो जगत्कृतौ श्रीकृष्णास्यम् देवता च बीजम् कारुणिकः प्रभु। विनियोगो भक्तियोगः प्रतिबन्धविनाशने
कृष्णाधरामृतास्वाद सिद्धिरत्र न संशयः। आनन्दः परमानन्दः श्रीकृष्णस्य कृपानिधिः दैवोद्धारप्रयत्नात्मा स्मृतिमात्रार्थिनाशनः। श्रीभागवतगूढार्थप्रकाशनपरायणः साकारब्रह्मवादैकस्थापको वेदपारगः। मायावादनिराकर्ता सर्ववादिनिरासकृत् भक्तिमार्गाब्जमार्तण्डः श्रीशूद्राद्युद्धृतिक्षमः। अङ्गीकृत्यैव गोपीशवल्लभीकृतमानवः अङ्गीकृतौ समर्यादो महाकारुणिको विभुः। अधेयदानदक्षश्च महोदारचरित्रवान् प्राकृतानुकृतिव्याज मोहितासुरमानुषः। वैश्वानरो वल्लभाख्यः तद्रूपो हितकृत्सताम् जनशिक्षाकृते कृष्णभक्तिकृन्निखिलेष्टतः। सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरुः स्वानन्दकुण्डलः पद्मदलायतविलोचनः। रसादृग्वृत्तिसंहृष्टदासदासी प्रियः पतिः रोषदृक्पातसंस्पृष्टभक्तद्विग्भक्तसेवितः। सुखसेव्यो दुराराध्यो दुर्लभङ्घ्रितरोरुह उग्रप्रतापो वाक्सीधूपूरिताशेषसेवक। श्रीभागवततीयूतसमुद्रमथनक्षमः तत्सारभूतरासस्त्रीभावपूरितविग्रह। सान्निध्यमात्रदत्तः श्रीकृष्णप्रेमाविमुक्तिदः रासलीलैकतात्पर्यः कृतयैकत्कथास्कृतः। विरहानुभवैकार्थसर्वत्यागोपदेशकः भक्त्याचारोपदेष्टा च कर्ममार्गप्रवर्तकः। यागादौ भक्तिमार्गैकसाधनत्वोपदेशकः पूर्णानन्दः पूर्णकामो वाक्पतिर्विबुधेश्वर। कृष्णनामसहस्रस्य वक्ता भक्तपरायणः भक्त्याचारोपदेशार्थनानावाक्यनिरूपकः। स्वास्थोज्झिताखिलप्राणप्रियत्तादृशवीक्षितः सदा सार्थकृताशेषसाधनः सर्वशक्तिधृक्। भक्तिप्रचारैककृते स्वान्वयसत्कृता स्ववंशे स्थापिता शेषस्वमाहात्म्यस्मयापः। पतिव्रता पतिः पारलौकिकैः कदानतः निगूढहृदयोऽनन्यभक्तेषु ज्ञापिताशयः। उपासनादिमार्गातिमुग्धमोहनिवारकः भक्तिमार्गे सर्वमार्गवैलक्षण्यानुभूतितः। पृथक्शरणमार्गोपदेष्टा श्रीकृष्णहार्दवित् प्रतिक्षणनिकुञ्जस्थलीलारसपूरितः। तत्कथाक्षिप्तचित्तस्तद्विस्मृतान्यो वृजप्रियः प्रियवृजस्थितिः पुष्टिलीलाकर्तारः प्रियः। भक्तेत्तापूरकः सर्वाज्ञातलीलोतिमोहन सर्वासक्तो भक्तमात्रासक्तः पतितपावनः। जयशोगानुसंवृष्टः हृदयाम्भोजविस्तरः यशपीयूषलहरी प्लावितान्यरसपर। लीलामृतरसार्द्रार्द्रीकृताखिलशरीरभृ गोवर्धनस्थित्युत्साहः तल्लीला प्रेमपूरितः। यज्ञभोक्ता यज्ञकर्ता चतुर्वर्गविशारदः सत्यप्रतिज्ञस्तुगुणातीतो नैविशारद। सकीर्तिवर्धनस्तत्त्वसूत्रभाष्यप्रदर्शकः मायावादस्तूलाग्निर्ब्रह्मवादनिरूपकः। अप्राकृताखिलाकल्पभूषितः त्रिलोकीभूषणम् भूमि भाग्यम् साजसुन्दरः। अशेषभक्तसम्प्रार्थचरणाब्जरजोधन नित्यानन्दनिधे प्रोक्तम् नाम्नामस्तोत्तरम् शतम्। शुद्धाविशुद्धबुद्धिर्यः पठत्यनुदिनम् जन सतदेकमना सिद्धिम् मुक्ताम् प्राप्नोत्यसंशयम्। तदप्राप्तौ वृतः मोक्षस्तदाप्तौ तद्गतार्थता। अतः सर्वोत्तमम् स्तोत्रम् यत्त्वम् कृष्णरसार्थिभिः इति श्रीमदग्निकुमारप्रोक्तम् सर्वोत्तमम् स्तोत्रम् सम्पूर्णम्। श्रीमद्वृन्दावनेन्दुप्रकटितरसिकानन्दकन्दोहरूप पूर्जद्रासादिलीलामृतजलधिधराक्रान्त सर्वोऽपि शश्वत्। तस्यैवात्मानुभावप्रकटनहृदयस्याज्ञया प्रादुरासीत्
भूमौ यस्तन्मनुष्यात् प्रतिरति तरुणस्थम् प्रपद्ये हुताशम् नावे भूयाद्भवांश्चेदलिधरणितलम् भूतनाथोदितासन्मार्गध्वन्तन्ततुल्या निगमपथगतौ देवसर्गेऽपि जाता घोषाधीशन्तदे मे कथमपि मनुजा प्राप्नुयुर्नैव देवी सृष्टिर्व्यर्था च भूयान्निजफलरहिता देववैश्वानरेशा नैजन्यो वागधीशात् प्रतिगणवसताम् भावमाज्ञातुमीष्टे यस्मात् साध्विस्वभावम् प्रकटयति वधूरग्रतः पत्युरेव तस्मात् श्रीवल्लभाक्षत्तदुदितवचनादन्यथा रूपयन्ति भ्रान्तायेते निसर्गत्रिदशरिपुतया केवलान्दन्तमोगा प्रादुर्भूतेन भूमौ वृजपतिचरणम् भोजसेवाक्षवत्मप्राकट्यम् यत्कृतन्ते तदुत निजकृते श्रीहुताशेति मन्ये यस्मादस्मिन् स्थितो यत्किमपि कथमपि क्वाप्युपाहर्तुमिच्छत्यद्धा तद्गोपिकेशस्य वदनकमले चारुहासे करोति उष्णत्रैकस्वभावोऽप्यतिशिशिरवचः कुञ्जपीयूषवृष्टार्चेष्वत्युग्रमो वा सुरनुषुयुगपत्तापमप्यत्र कुर्वन् तस्मिन् कृष्णास्तत्वान्तम् प्रकटयसि च नो भूतदेवत्वमेतद् यस्मादानन्ददम् श्रीविजयजननिचये नाशकम् चासुराग्ने आम्नायुक्तम् यदम्भो भवनमनलतस्तस्य सत्यम् विभो सर्गादौ भूतरूपादभवदनलत पुष्करम् भूतरूपम् आनन्दैकस्वरूपात् तदधिभूयदभूत्कृष्णसेवार्थाभ्युश्चानन्दैकस्वरूपस्तदखिलमुचितम् हेतुसाम्यम् हि कार्ये स्वामिन् श्रीवल्लभाग्नेक्षणमपि भवतः प्रपात प्राणप्रेष्ठव्रजाधीश्वरवदन दिदृक्षार्चितापो जनेषु यत्प्रादुर्भावमाप्नोत्युततरमिदम् यत्तु पश्चादपीत्थम् दृष्टेत्यस्मिन्मुखेन्दौ प्रसुरतरमुदेत्येव तच्चित्रमेतत् अज्ञानाद्यन्धकारप्रमनपतुताख्यापनाय त्रिलोक्यम् अग्नित्वम् वर्णितन्ते कैभिरपि सदा वस्तुतः कृष्णेव प्रादुर्भूतो भवानित्यनुभवनिगमाद्युक्तमानैरवेत्य त्वाम् श्रीश्रीवल्लभे मे सुलभुभजना गोकुलेशम् भजन्ते श्रीमद्विठ्ठलदीक्षितोरितम् श्रीवल्लभाष्टकम् सम्पूर्ण कृष्णप्रेमामृतरसभरेणातिभरिता विहारान् कुर्वाणा वृजपतिविहाराब्धिषु सदा प्रिया गोपी भर्तुः स्फुरतु सततम् वल्लभ इति तथावत्यस्माकम् हृदि सुभगमूर्तेः सकरुणा श्रीभागवतप्रतिपदमणिवरभावम् सुभूषितामूर्ति श्रीवल्लभाभिधानस्तनोतु निजदासस्य सौभाग्यम् मायावादतमो निरस्य मधुभित्सेवाच्यवत्माद्भुतम् श्रीमद्गोकुलनाथ सङ्गमसुधा सम्प्रापकम् तत्क्षणात् दुष्प्रापम् प्रकटीचकार करुणारागातिसम्मोहनः स श्रीवल्लभभानुरुल्लसति य श्रीवल्लवी शान्तरः सचित्पाण्डित्यम् चेन्न निगमगतिस्तापि यदि न प्रियाता तापि स्याद्यदि न हरिमार्गे परिचय यदि स्यात् सोऽपि श्रीविजपतिरतिर्नेति निखिलैः गुणैरन्यः को वा विलसति विना वल्लभवरम् मायावादिकरीन्द्रदत्तदलनेनास्यन्दुराजुद्गत श्रीमद्भागवतात्तदुर्लभसुधा वर्षेण वेदोक्तिभिः राधावल्लभते वया तदुचितप्रेम्णोपदेशैरपि श्रीमद्वल्लभनामधेयसदृशो भावी न भूतोऽस्त्यपि यदङ्घ्रिणकमण्डलप्रसृतवारिपीयूषयुग्वराङ्गहृतयै कलिस्तृणमिवेह तुच्छीकृत
व्रजाधिपतिरिन्दिरा प्रभृतिमृग्यपादाम्बुजक्षणेन परितोषितस्तदनुगत्वमेवास्तु मे अघौघतमसावृतम् कलिभुजङ्गमासादितम् जगद्विषयसागरे पतितमस्वधर्मे रतम् यदीक्षणसुधानिधि समुदितोऽनुकम्पामृतादमृत्युमकरोत्क्षणादरणमस्तु मे तत्पदम् इति श्रीविठ्ठलेश्वर विरचितम् श्रीकृष्णप्रेमामृतस्तोत्रम् सम्पूर्णम्। यन्नामार्कोदयात् पापध्वान्तराशिः प्रशाम्यति विकसन्ति हृदध्यानि तन्नामानि सदाश्रये आनुष्टुभम् यच्छन्द ऋषिरग्निकुमारजः सर्वशक्तिसमायुक्तो देवश्रीवल्लभात्मजः विनियोगः समस्तेष्टसिद्ध्यर्थे विनिरूपितः श्रीविठ्ठलकृपासिन्धुर्भक्तवश्योऽति सुन्दर कृष्णलीलारसाविष्टः श्रीमान् वल्लभनन्दन दुर्दृश्यो भक्तसन्दृश्यो भक्तिगम्यो भयापः अनन्यभक्तहृदयो दीनानाथैकसंशयः राजीवलोचनो रासलीलारसमहोदधि धर्मसेतुर्भक्तिसेतुर्सुखसेव्यो विजेश्वर भक्तशोकापः शान्तः सर्वज्ञः सर्वकामद रुक्मणीरमण श्रीशो भक्तरत्नपरीक्षकः भक्तरक्षैकदक्ष श्रीकृष्णभक्तिप्रवर्तकः महासुरतिरस्कर्ता सर्वशास्त्रविदग्रणी कर्मजाड्यविदुष्णांशु भक्तनेत्रसुधाकर महालक्ष्मी गर्भरत्नम् कृष्णवत्नसमुद्भव भक्तचिन्तामणिर्भक्तकल्पद्रुमनवाङ्कुरः श्रीगोकुलकृतावासः कालिन्दीपुलिनप्रियः गोवर्धनागमरतः प्रियवृन्दावनाचल गोवर्धनाद्रुमकृतम् महेन्द्रमदविप्रियः कृष्णलीलैकसर्वस्वः श्रीभागवतभाववित् पुत्रत्ववत्सितपथप्रसारसुविचारकः ब्रजेश्वरप्रीतिकर्ता तन्निमन्त्रणभोजक बाललीलादिसुप्रीतो गोपीसम्बन्धितस्तः अतिगम्भीरतात्पर्यः कथनीयगुणाकरः पितृवंशोदधिविधुत्वानुरूपसुतप्रसु दिक्चक्रवर्तिसत्कीर्तिर्महोज्ज्वलचरित्रवान् अनेकक्षितपश्येणीमूर्धासक्तपदाम्बुजः विप्रदारिद्र्यदावाग्निर्भूदेवाग्निप्रपूजकः को ब्राह्मणप्राणरक्षापरः सत्यपरायणः युवश्रुतिपथः शश्वन्महामकरः प्रभु कृष्णानुग्रहसंलभ्यो महापतितपावनः अनेकमार्गसन्तुष्ट जीवस्वास्थ्यप्रदो महान् नानाभ्रमनिराकर्ता भक्ताज्ञानभिदुत्तमः महापुरुषसख्यातिर्महापुरुषविग्रह दर्शनीयतमो वाग्मी मायावादनिरासकृत् सदा प्रसन्नवदनो मुग्धस्मितमुखाम्बुजः प्रेमार्गदृग्विशालाक्षश्रुतिमण्डलमण्डन त्रिजगद्व्यापितकीर्ति धवलीकृतमीशतः वाक्सुधाकृष्टभक्तान्तःकरणशत्रुतापनः भक्तसम्प्रार्थितकरो दासदासीप्सितप्रदः अचिन्त्यमहिमानेयो विस्मयास्पदविग्रह भक्तक्लेशासः सर्वसहो भक्तकृते वशः आचार्यरत्नम् सर्वानुग्रहकृन्मन्त्रवित्तमः सर्वस्वदानकुशलो गीतसङ्गीतसागर गोवर्धनाचलसखो गोपगो गोपिकाप्रियः चिन्तितज्ञो महाबुद्धिर्जगद्वन्द्यपदाम्बुजः जगदाश्चर्यरसकृत्तदा कृष्णकथाप्रियः सुखोदर्ककृतीः सर्वसन्देहच्छेददक्षिणः स्वपक्षरक्षणे रक्षप्रतिपक्षक्षयङ्कर गोपिकाविरहाविष्टः कृष्णात्मास्य समर्पकः निवेदिभक्तसर्वस्व शरणाद्वप्रदर्शक श्रीकृष्णानुग्रहीतैकप्रार्थनीयपदाम्बुजः इमानि नामरत्नानि श्रीविठ्ठलपदाम्बुजम् ध्यात्वा तदेकशरणो यः कथेत्स हरिम् लभेत् यद्यन्मनस्यभिध्यायेत् तत्तदाप्नोत्यसंशयम् नामरत्नाभिदमिदम् स्तोत्रम् यः प्रपठेत्सुधि तदीयत्वम् ग्रहाणाशु प्रार्थनेतु मम प्रभो इति श्रीविठ्ठलपदाम्बोजमकरन्दविशोनिशम्
इयं श्रीरघुनाथस्य कीर्तिर्विजयकेतरम् इति श्रीरघुनाथविरचितं नाम रत्नात्रयस्तोत्रं सम्पूर्णम्।